श्री सांब सदाशिवाय नमः। हरिः ओम नमस्ते रुद्रमण्यभवतोतैकवे नमः। बाहुव्यामुदरे नमः। जाते रुद्रशिवातनो रघोरवावकाशनीतयन सन्वासन्तमय गृहसन्ताविचाकसे जामिगुङ्गुसन्तस्य वर्गतवे शिवाङ्गृतदान गुरुमः गुंसे वृगन्वता शिवेन वसदाद्वादिशादनमनावशिषदानः श्रमिजवदशोस्मना सत्ता देवतदेव प्रापतमो देव विचाकञ्जसरमञ्जमहञ्जरान्योद्राचिः प्राश्वासोस्ताम्रोणवतौरस्मङ्गलः जयचेतवरुद्राविदो सिद्धाः सहस्रसवैखागुहेणैमह्य सोजवतिपादशन्दनिशन्दः सहस्रष्टोमयादिधानमोऽस्ति नीलग्रीवासहस्राजय मेडिक्यातो जहस्वानमहं देव्य ग्रन्थमाप्रवञ्चनमस्तैरात्मजन्मजास्तदेहस्तैगवापराधवगुभोपवा विजन्नो कवर्तनविशल्यबाणमवतानिशल्यसायिघोषणिकं विधिः साते वदेनो तयास्मान् विश्वतसमयस्मया परिवजापदे जन्मनो हितरास्मान् विडक्विस्वदातस्मान् देहि धम्म अवततनिष्ठगुं सहस्राजसदेहदेनिश्रेशल्यनाम काशिवो नः स्मनाहवनसायुधाय नाततादिभिर्विभाव्यामुदरे नमो बाहुवेन्तवदन्मने मानवहन्तवनमानवकमानव चन्दवनमानव चितम्ममानव देहि वितरम्मोत्रमात्रमानाप्रियसन्गो रुद्ररेरिकामानसगेतने मानायिमानगोखमानस्वेह्रेरिघामानो वीरानुदर्वामिनो वदिविह विद्वन्तः स्नमितवाहवामहे नमो हिरण्यवाहवे सेनानिधृतानर्दये नमो नमो वृषेभ्यो हरिकेशेभ्यः वसुनामदये नमो नमः श्रीविजयराजमगे देवतीनामदये नमो नमः हरिकेशाय वैदने प्रशानपदये नमो नमो वृषाय व्याजनेनानपदये नमो नमो भवशेते जगन्नामपदये नमो नमो रुद्रातदायिने क्षेत्राणपदये नमो नमः सुताय हन्देवनानपदये नमो नमो रोहिताय नमो रोहिताजपदये प्रशानपदये नमो नमो वन्दे वरसुपदये श्रीरामपदये नमो नमो मन्त्रिणे वाणिज्यप्रशानपदये नमो नमो चैगोकाय वन्दे देवतीनामपदये नमो नमः कृष्णाय नमः कृष्णाय दावदये सदवानामपदये नमो नमः सहमाननि व्याजनाव्याजनेनामपदये नमो नमो निखङ्गेककुभायस्तेनानपदये नमो नमो निचरे उर्जरायण्यानपदये नमो नमो वञ्चरे वरवञ्चरे स्थायोनामपदये नमो नमो निखङ्गैकमदेशनानपदये नमो नमो इखमदिवदनवाय वसवो नमो नमः तन्वानेभ्यः प्रदाने वसवो नमो नमः शम्भो सर्वसवो नमो नमो सबो नमो नमः वृषर्वः नमो वृषर्वोद्वद्वसवो नमो नमः सवद्वजाग्रतवसवो नमो नमः शयने व्यासिने वसवो नमो नमः तिषद्वदावद्वसवो नमो नमः सवाभ्यः नमः सवावदिवसवो नमो नमः शैव्यसवदिवसवो नमो नमः व्याधिनेभ्यो विद्यादिवसवो नमो नमो गणावत्रिवदिवसवो नमो नमो गणेभ्यः गणपतिवसवो नमो नमो भ्रातेभ्यो भ्रातवदिवसवो नमो नमो वृषेभ्यो घृतपदिवसवो नमो नमो विरूपेभ्यो विश्वरूपैवसवो नमो नमः सेनाभ्यः सेनानिवसवो नमो नमो अर्थेभ्यो नमो नमः द्रव्यः संग्रहितद्रव्यसवो नमो नमो माधव्यवर्गेभ्यसवो नमः नमः चतुर्थकारेभ्यसवो नमो नमः कुलालेभ्यः कर्मारेभ्यसवो नमो नमो निखादेभ्यः पुंदिशेभ्यसवो नमो नमः सनिभमृगेभ्यसवो नमो नमः सव्यः सवदिभ्यसवो नमो नमो वाजरुद्राजनमो सर्वाजपसवदेशो नीलग्रीवासिकण्ठाय नमः कवर्दिने च विक्रकेशाय नमः सहस्राय च सदन्वने समग्रचराय च हविषाय नमो विष्णुमाय खमते नमो रस्वाय नमो महामनाय नमो प्रियते सवरिह्यते नमो वरदाय सवर्ते नमो ग्नाय च वर्तमाय नमः सवे नमः सभे सहस्राय नमः श्रीघ्याय च सेभ्याय मर्म्याय च वसन्याय नमनादेयाय च देव्याय नमो ज्येष्ठाय वनिष्ठाय वरुजाय वरदाय नमो दिवाय भगवाय गणपतिहाय नमः सोभ्याय नमः सोभ्याय प्रतिशर्याय नमो जयम्याय च सेम्याय च लोक्याय च वसन्याय नमो वरदाय गलियाय च नमो वन्याय च कक्षाय नमो सर्वाय प्रतिश्रवाय नमः सुगणाय च सुरदाय नमो सुराय च वेदिने च मोबलविने नमो बलविने च गवतिने च वर्मिने च मरुदिने च श्रुताय च श्रुतशन्याय च मधुन्दिव्याय च नन्याय च मधुषवे नमो दिशवे नमो विशाज मणिखङ्गणे च कुमति नमो दिशैखवे च आयुर्ने नमः स्वाहाय च सर्वने नमः सूर्याय च वत्याय नमः काट्याय च नीप्याय नमः कुल्याय च सरकाय नमः नादे वै शन्ताय नमः कुप्याय नमः कुप्याय च वत्याय नमः विद्याय च वै नमः ज्ञाय च विद्याय नमः वरिख्याय नमो वात्याय नमो वात्याय च जगमाय वासवाय सोमाय जरतराय साम्राय जरणाय संगवे नमः संगवे च वसवते नमो राज हिमाय समग्रेवताय च देवराय महांत्रे च हनीयसे नमो वृषेभ्यो हरिकेशव नमः साराय नमः समवाय च महवाय च संगराय च मस्कराय च शिवाय शिवराय नमः वारजाय वारजाय नमः प्रतरणाय च तरणाय च प्रकाय च गलियाय सख्याय च फेनियाय च महासिकर्याय नमः सिकर्याय च प्रवर्जाय च केनुशिलाय च शरणाय च भगवते तुलसेय नमः नैन्याय च रोदयाय नमः वरदाय नमः वरदाय वशाय नमः सर्वे च गजाय नमः दज्जाय च निवेक्षाय च काट्याय च गौरीष्ठाय नमः सुख्याय नमः सुख्याय च हरिताय नमः वाङ्मसव्याय च रजसाय नमः लभ्याय च लभ्याय नमः वर्व्याय च सर्व्याय नमः पर्णाय च पर्णसदा च गुणवणाय च विघ्नते नमः खिदते प्रखिदते गुणोधनश्रेयो सबो नमो नमो वाहगृगेभ्यो देवानां कृतैभ्यो नमो विष्णुर्गेभ्यो नमो विष्णुर्गेभ्यो नमः निरतेभ्यः द्राव्येन स्वरेता चित्रनीललोहिता सम्प्रदानाम्नि कमसो नमः भर्वाङ्मोचनः किञ्चनां वाताय भारतराजवशेखवर्धिने च धीराधुरामये मदेः यदा समतदेवरे चतुस्वरे शम्भुरां नामे स्मिन्नाथरम्माजानदरिद्र शिवात्मनः शिवा विश्वाहा वेगदे शिवारत्सिवेगदीतय नमः जीवसि पर्णो रुद्रशे हेतिमणकुलते दुर्मातृगायो अवस्नामदिसनुगामिनिष्टुकादनाय मेणामि कृष्णवशिवतवशिवोनः तुनाः बलमें सादिन्ददाकृतिं वसनात्मनागोर्दागे विदुर्द्रविलोकनमसयस्तवः जातशास्त्रुहेतयन् सुनिभवन्तुलाः सहस्राणि सहस्रसोवाः वस्तुहेतयाः तासामीशानो भगवः प्राचीनां काकुले संख्याका सहस्राणि चेतुरादिब्रह्म तेघाकुसहस्रैव जनेव धर्माधर्मस्य महरवन्तरिषेवादि तेघाकुसहस्रैव जनेव धर्माधर्मसि नीलग्रीवाः सिकण्डादिभगोरुद्राविस्तृताः तेघाकुसहस्रैव जनेव धर्माधर्मसि नीलग्रीवाः सिकण्डाः सर्वादाः समाद्राः तेघाकुसहस्रैव जनेव धर्माधर्मसि जय विचेकसर्विञ्चरा नीलग्रीवा विलोहिताः तेघाकुसहस्रैव जनेव धर्माधर्मसि जय
हे भूतानां पतिवते विशिकासाः कवर्तिनाः कामसादरे वदनेवदनमानतमसि जे पदां बदरे चल्लवदाज दहाले कामसादरे वदनेवदनमानतमसि जे तत्रांतरदिशिकासानि गंग्रहाले कामसादरे वदनेवदनमानतमसि जे कादरे गोत्यानन्दे कामसादरे वदनेवदनमानतमसि जे दावसभूया कुंसदति सुरद्रावितसिरे ते कामसादरे वदनेवदनमानतमसि नवस्तुते जे हम्बरि स्वाहा दिव्योदसराजदशरथनादशमकैकर्दशोतिचर्दशोत्वा ते वरमस्तेन वन्दतेन वन्दतेन जलिवसनदेशमे खाञ्जामे रघमानव वस्त्रद्रव्यजन्तरिक्षे जगम्बादैकवाहाति करसराजदशरथनादशमकैकर्दशोतिचर्दशोत्वाहाति वरमस्तेन वन्दतेन वेणन्दतेन जलिवसनदेशमे खाञ्जामे रघमानव वस्त्रद्रव्यजन्तरिक्षे प्रथमं जेखामन्दरिकवाहाति करसराजदशरथनादशमकैकर्दशोतिचर्दशोत्वाहाति वरमस्तेन वन्दतेन वेणन्दतेन जलिवसनदेशमे खाञ्जामे रघमानव हरिः वैकुं सोमर्सने हुवतः वृदावन्तः सेमे हे श्रीरुद्रभागाः सस्वतामिकातञ्चलस्वायकर्वागापदेवसु अवरुद्रामति महाजवले वक्रमकमास्थानवसस्करधानः श्रेयसस्करतथानवसायता वेगदमजवेगदङ्गवेस्वाभिर्खाय वेगदमासगमे खायमे क्षेत्रमकुन्द्रामय सुगन्धिपुष्पवर्धनमौर्वारुणात्रमकुन्द्रामय सुगन्धिपेद्वेदरमौर्वारुणादेतरमुक्षमामधा एतदेरुद्रावसन्तेन वरमोर्जवतो हीयवतरहन् भाविनाकालसाहकृतवासायिकुं सन्नहासिवोतिः त्रायितं तवनग्नेः गच्छवचत्रायितमस्ते होत्रायितं तन्नस्तुरायितमा ॐ शिवो नामास्पदिते पितानमस्य समावाहिगुं सिंहि निवसयन् देखेन देवव्रतराजस्वभासवदासाय सुविर्जाय